लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। यो नित्यमच्युतपदाम्बुजयुग्मरुग्माव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये। अस्याः सभायाः सभाध्यक्ष महाभागाः एवंत अधिमंचं विराजमानाः आचार्याः अस्य विश्ववैदिक विज्ञान सम्मेलनस्य अस्य सत्रस्य प्रथम वक्तारूपेण माम् उक्तवन्तः अतः मया यथामतिं मानव जीवने यज्ञस्य प्रासंगिकता यज्ञस्य उद्देश्यं किम् आसीत् वेदेन किम् उच्यते अस्माकं यत् सर्वं जगत् वर्तते तत् यज्ञमाध्यमेन सर्वत्र भवति। यतोहि भगवता अपि यज्ञं कुर्वन्ति अहर्निशम्। यथा यज्ञेन यज्ञमयजन्ते देवास्तानि धर्माणि प्रथमान्यासन् तस्मात् यज्ञात् सर्वौत हरितः सामानि जज्ञिरे। सर्वेषाम् उत्पत्तिः यज्ञमाध्यमेनैव भवति। अतः अस्माकं यज्जीवनं वर्तते तदपि यज्ञमय जीवनं वर्तते इति किंचित् शास्त्रं परिशील्य वक्तुकामोऽस्मि। अस्माकं भारतीय परंपरासु तत्त्वदर्शी ऋषयः यज्ञप्रक्रियां वैदिक सनातन धर्मस्य पिता इति उक्तवन्तः। येन मानव जीवनस्य समग्र दर्शनं सन्निहितं तत्र वर्तते। अस्य यज्ञमय जीवनस्य आवश्यकतायाः जनक याज्ञवल्क्य संवादेन ज्ञायते। अस्माभिः महर्षि याज्ञवल्क्येन यज्ञः परिभाषयन् यज्ञमय जीवनम् उपदिष्टं वर्तते। यज्ञ शब्दस्य सामान्यतया अर्थं भवति देव पूजा संगति कर्ण तथा दानञ्च। यज्ञेन समाज कल्याणादि दिव्य प्रयोजनेभ्यः एकीभूय व्यक्तित्व निर्माणं वेद विहित आचरणेन मानवीय जीवने सकारात्मकं दैवीय प्रभावं निश्चप्रचं भवत्येव। येन मनुष्याः श्रेष्ठत्वं प्राप्नुवन्ति। यथा तत्र ईशेतोर्जत्वा वायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणि इत्यादि वर्तते। तथा च तेषु मनुष्येषु शोभनं गुणं स्वतः स्फुरयन्ति। एवं प्रकारेण अनेक विधयज्ञानाम् अनुष्ठानम् अस्माकं भारतीय परंपरासु अनुष्ठीयन्ते। तत्तद् विध प्रकारकैः यज्ञैः विभिन्न कामनाभ्यः अनेक विध मनोवांछित फलानां प्राप्तिरपि भवति। मनुष्यस्य जीवनाय यज्ञः वेदवाङ्मयस्य मार्गदर्शकम् अपि अस्ति। प्रपञ्चे अस्मिन् यज्ञ जीवनम् एव कल्याणस्य मार्गं प्रशस्तं करोति। यथा हि वेदोक्तमन्त्रं श्रूयते यथा दधे मां वातं कल्याणी मा वदामि जनेभ्यः इत्यादि वर्तते। यद् मानव जीवनम् एका सृष्टिः वर्तते। इयमेव एका सृष्टिः मानव जीवनस्य एव उन्नतिः कथिता वर्तते। यतोहि सत्प्रवृत्त्या यज्ञेषु भूतम् आहूतिभिः समग्रस्य जगतः करं वर्तते। अनेनैव धर्मार्थ काम मोक्ष चतुर्विध फलानां प्राप्तिर्भवति तथा समृद्धिरपि भवति। यथा हि स्मर्यते सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोस्तु इष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु नः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ।
यह यज्ञं न अनुष्ठिष्ठति सः लोके अस्मिन् तथा परलोके सुखमय जीवनं न जीवितुं शक्नोति। तथा च यज्ञविहीनाः मानवाः अपवित्राः अपि भवन्ति इति उक्तं वर्तते। नास्ति यज्ञस्य लोको वै नायज्ञो विन्दते शुभम् अयज्ञो न च पूतात्मा सस्यस्तिच्छिन्न पूर्णवत्। वेदेषु उपदिष्टं वर्तते यत् वेदोपदिष्ट यथाविधि यज्ञानां कर्मणाम् अनुष्ठानेन समग्रस्य अस्य जगतः समृद्धिर्भवति। यथा हि श्रूयते यस्मिन् प्रियो देवानां दातुर्य भूया समृद्ध्यतामुपमादो नमतु। अत्र सांसारिक सुखभोग्य साधनैः सह सर्वाः कामनाः पूरयति तथैव तेन तस्य जीवनं निर्मलत्वं भवति। यज्ञोऽयं सर्वकामधुक् यज्ञानाम् अनुष्ठानेन सर्वासां कामनानां पूर्तिरपि भवति। यदा मानवः स्वजीवनं वेदोपदिष्ट यज्ञमार्गम् अनुसरति चेत् तस्मिन् सत्त्वबुद्धिः शुद्धवाणी मनोशुद्धिः सम्पद्यन्ते। तथैव दिव्यगुणानाम् अपि प्राप्तिर्भवति यज्ञमाध्यमेन। येन मानवः देवत्वं प्राप्तुं सामर्थ्यं प्राप्नोति। तथा च सः मानवः लोककल्याणाय जगत्कल्याणाय निष्कामभावनया प्रवृत्तोर्भवति। यतोहि तस्मिन् यज्ञस्य कारणात् तस्य जीवनं तस्य अन्तःकरणे यत् दुर्गुणं भवति तत् यज्ञं प्रभावेन अपगच्छति। तथा च सः स्वजीवनेन सह सर्वेभ्यः कल्याणकर्ता भवति। यथा गृहामा बिभीतमा वै पद्ममूर्धं बिभ्रत एमसि तथा च उक्तं वर्तते यतः अयज्ञीयो हतवर्चा भवति अथर्ववेदे। अर्थात यज्ञ विमुखस्य पुरुषस्य तेजः वर्चः न भवति नष्टं भवति। यज्ञेन पापैः बहुभिर्विमुक्तः प्राप्नोति लोकान् परमस्य विष्णोः। अर्थात यज्ञेन बहुभिः पापैः विमुक्ताः विष्णोः परमं पदं प्राप्नोति। तथा च श्रूयते यत् य एनं परिषेदन्ति समादधति चक्षसे सम्प्रेद्धो अग्नि जिह्वाभिरुदेहु हृदयादधि। अर्थात येऽपि मनुष्याः अग्ने परितः उपविश्य होमादिकं कुर्वन्ति ते स्वस्मात् श्रेष्ठतमम् अपरं कार्यं नास्ति। आध्यात्मिकं चाधिदैवमाधिभौतिकमेव च एतत् तापत्रयं प्रोक्तम् आत्मभिर्नराधिपः यस्माद् वै त्रायते दुःखात् यजमानं हुतौ नलः तस्मात् तु विधिवत् प्रोक्तम् अग्निहोत्रम् इति श्रुतः। यथा विधि यज्ञादि अनुष्ठानेन आदिदैविकम् आदिभौतिकं तथा आध्यात्मिकम् एतत् त्रिविधतापानाम् अग्निना यजमानानां दुःखैः रक्षणत्वात् वेदे एतत् अग्निहोत्र नाम्ना ज्ञायते। श्रूयते च अग्निहोत्रं जुहुयात् स्वर्गकामः स्वर्गकामनया अग्निहोत्रं भावयेत् इति वर्तते। नास्ति यज्ञसमं दानं नास्ति यज्ञसमो विधिः। मनुष्याः यदि यज्ञं कुर्वन्ति चेत् तेन यज्ञेन देवाः सन्तुष्टः भूत्वा समग्रस्य जगतः कल्याणं कुर्वन्ति। यज्ञानुष्ठानेन इह लोके तथा परलोके अपि मनो विलसितफलं प्राप्यते इति श्रुतिस्मृतिपुराणादिषु अपि नित्यानुष्ठानाय उपदिष्टं वर्तते। प्रजापतिना देवादिरपि जगत्कल्याणाय यज्ञानुष्ठानं कृतं वर्तते। अतः एवं श्री विष्णुसहस्रनाम्नि अपि यज्ञकृत् इति वर्तते। यज्ञस्य व्याख्यां कुर्वन् भट्टपादाः कथितवन्तः जगद्हिताय आदौ यज्ञं सृजति इति। श्रीमद्भागवत महापुराणे अपि भगवन् नारायणस्य यज्ञशरीरस्य प्रतिपादनं कुर्वन् कथ्यते यद्रोमगर्तेषु निलिल्युरध्वरास्तस्मै नमः कारणसूकरायते स्रक्तुण्ड आसीत् स वै ईशनाशयो रिडोदरे तमसः कर्णरन्ध्रे प्राश्रित्रमास्ये ग्रसने ग्रहास्तुत्ये यच्च वर्णन्ते भगवन्नाग्निहोत्रम्। एवं प्रकारेण सर्वत्र भगवता अपि यज्ञमहिमा प्रतिपादनं कृतं प्राप्यते। प्राचीनकाले अपि सर्वे अग्नि उपासकाः अग्निहोत्रिश्च भवन्ति स्म। अग्निहोत्रस्य प्रभावेन सर्वत्र प्रजासु शोकभय रोगव्याधि चौर्यादि दोषाः न भवन्ति स्म। सर्वे पुत्रपुत्रादि धनधान्यादीनां सम्पन्नाः आसन्। एवं प्रकारेण यज्ञमय जीवनस्य विशेष महत्त्वं प्रतिपादनं
वेदेषु उपदिष्टं वर्तते। इत्थं प्रकारेण अस्यां संगोष्ठ्यां वक्तुम् अवकाशं दत्तवत्यः कर्तव्यं निवेद्य विरवामि। विस्तरात् इति।